श्रीमद् वाल्मीकि रामायणं सुंदरकांडं षट्त्रिं शह सर्गः भूय एव महातेज हनुमान पवनात्मजः अब्रवीत् प्रश्रितं वाक्यं सीता प्रत्यय कारणात् वानरोहं महाभागे दूतो रामस्य दीमतः राम नामांकितं देचेतं अपश्य देव्यंगुलीयकं प्रत्ययातं तवानीतं तेन महात्मना

आरुतद्वदनं तस्यास् ताम्रशुक्लाय ते क्षणं बभूव हर्षोदग्रं च बाला वर्तुसन्देश हर्षिता परितुष्टा कृत्वा प्रशशं समहाकपिं विक्रान्तस्त्वं समस्व प्राजस्वरोतम यनेदम राक्षसप्व प्रदर्शित शतयो जन विस्तीर्ण सागरो मकराल विक्रमश्लाघनीय क्रमता गोष्पदी नहि त्वां प्राकृतं मन्ये वानरं वानर यस्य ते नास्ति सन्त्रासो रावणादपि सम्भ्रमः अर्हसे च कपि श्रेष्ठ मया समभिभाषितुं यद्यसि प्रेषितस्तेन रामेण विदितात्मना प्रेषयिष्यति दुर्दशो रामो न ह्यपरीक्षितम् पराक्रम पराक्रममभिज्ञाय मत्सकाशं विशेषतः दिष्टया च कुशली रामो धर्मात्मा सत्य संगर लक्ष्मण श महातेज सुमित्रानंदवर्धन कुशली यदि काकुस्थ कि सागरे मेखला महीम दहति कोपेन युगांताग्रि यु, युगांताग्निरीवोति अथवा शक्तिमत तो, सुरा निग्रहे ममैव तु न दुःखानामा अस्ति मन्ये विपर्ययः कच्छिन्न व्यतते रामः कश्चिन्न परितप्यते उत्तराणि च कार्याणि कुरुते पुरुषोत्तमः कच्चिन्नदीनसम्भ्रान्तः कार्येषु च न मुह्यति कच्चित् पुरुषकार्याणि कुरुते नृपते सुतः सेवते सेवतेषु सुहृ सुहृदि मित्रु च मित्रानि तित्री लित्रेष्चा बिगम्यते कचि कल्याण मित्र मित्रैश्चा पुरस्कृत कच्चिदास्वा प्रसाद पार्थिवात्मज <coughs>

कौसल्यायास्तै अतथामित्रायास्तथैव च अभीक्ष्णं श्रूयते कच्चि कुशलं भरतस्य च मन्निमित्तेन मानार्हः कच्चित् शोकेन राघवः कच्चिन्नामना रामः कच्चिन् कच्चिदिणी भीमा भर तो भ्रातृवत्सल ध्वजिनी मंत्रिर्गुप्ता प्रेषयति मत्ते वानराधिपतिश्रीमा सुग्रीवः मत्कृते वानरा मृते हरिभिवीरवृत दन्तनखायुदैः कच्चिच लक्ष्मणशूरः सुमित्रानन्दवर्धनः जालेन राक्षसान् विदमिष्यति रौद्रेण कच्चिदस्त्रेण रामेण निहतं रणे द्रक्ष्यां यल्पेन कालेन रावणं सुसुहृज्जनं कच्छिन्न तदे मम समानवर्णं तस्य आननं पद्म समानगंधी मया विनाशुष्यति शोकदीनम जलक्षये पद्ममिवाप तेन इवा इवातपेन धर्मापदेशात्यजत स्वराज्यं मां छाप्यरण्यं नैतपताते नासीद्यता नबीन

तीव देवी वचनं महार्तं वा नरेन्द्रम् मधुरार्थमुक्त्वा श्रोतुं पुनस्तस्य वचोऽपि रामार्थयुक्तं रामार्थयुक्तम् विरराम राम सीताया वचनं श्रुत्वा मारुतिर्भीमविक्रमः शिरस्य अञ्जलिमाधाय वाक्यमुत्तरमब्रवी न त्वा मिहस्तां जानीते रामः कमललोचनः तेन त्वां नानयत्याशु शचीमिव पुरन्दरः श्रुत्वैव च वचो मह्यं क्षिप्रयेष्यति राघवः चमुं प्रकर्षय प्रकर्षयन् प्रकर्षन् महतीं हरिवृक्षगणसंयुगाम् ै रक्षोभ्यं वरुणालयं करिष्यति पुरीं लङ्कां काकुस्थशान्तराक्षसां तत्र यदन्तरा मृत्युर्यदि देवा महासुराः स्थास्यन्ति पतिरामस्य सतानपि वदिष्यति तवा जेनार्ये शोकेन परिपूरितः रामः सिंहादित इव च ते देवि शपे मूलफलेन च मलयेन च विन्द्येन मेरुना दर् दर्दुरेण च यथा मुनम् सुनयनं वल्गु बिम्बोष्टं चारुकुण्डलम् मुखं द्रक्ष्यति रामस्य मुखं द्रक्ष्यसि रामस्य पूर्णचन्द्रमिवोदितं क्षिप्रं द्रक्ष्यसि वैदेही रामं प्रस्रवणे गिरौ शतक्रतुमिवासी नागपृष्ठस्य मूर्धनि न मां न मां सम्राघवो भुङ्क्ते न चैव न चैव मधुसेवते वन्यं सुविहितं नित्यं भक्तमश्नाति पञ्चमम्

नित्यं ध्यानपरो रामो नित्यं शोकपरायणः नान्यचिन्तयते किञ्चित् सतु कामवशं गतः अनिद्रः सततं रामः न रोत्तमः सीतेति मधुरां वाणीं व्याहरन् प्रतिबुध्यते दृष्ट्वा फलं वा पुष्पं वा यथान्यत् स्त्रीमनोहरं बहुशोहा प्रियेत्येवम् अश्वसं अश्वसंस्त्वा त्वमि अभिभाषते स देवि नित्यं परितप्यमानस् तवामेव त्वामेव सीतेत्यभिभाषमान स देवि नित्यं परितप्यमानस् त्वामेव सीतेत्यभिभाषमानः धृतव्रतो राजसुतो महात्मा तवैव लाभाय कृतप्रयत्नः स रामसंकीर्तनवीतशोका रामस्य शोकेन समानशोका शरन्मुखेनाम्बु बुधो शेचन चन्द्र विश् निषेव वैदेह सुता बभूव इत्याश्रे श्रीमद् रामायणे वाल्मीकिए आदिकाव्ये सुंदरकाण्डे शत्रुघर्ष सर्गः